हितोपदेश संबंधिनी द्वितीय व्याख्याने भवतां स्वागतं कुर्वन् अहं हर्षम् अनुभवामि। अत्र अस्मिन् द्वितीये विभागे वयं मित्रलाभस्य कासाञ्चित् कथानां विषये ज्ञास्यामः। तदनन्तरं तस्य उपसंहारादिकं पठिष्यामः। भवन्तः पूर्वं पठितवन्तः यत् नीतिकथानाम् उद्भवः विकासश्च कदा अभवत्। भवन्तः तदानीं ज्ञातवन्तः सन्ति यत् नीतिकथानाम् उद्भवः वैदिककाले एव समभवत्। वेदेषु, उपनिषत्सु, अन्येषु च तादृशेषु ग्रन्थेषु नीतिकथानां बीजानि लभ्यन्ते। तदनन्तरम् अस्माभिः लोककथानां विषयेपि चर्चितं पूर्वस्मिन् व्याख्याने। अनन्तरं कथासाहित्यस्य उद्गमविकासादि प्रसंगे अतीव संक्षेपेण अस्माभिः पंचतंत्रस्य परिचयः अपि प्राप्तः। अयं हि पंचतंत्रग्रन्थः वस्तुतः हितोपदेशस्य उपजीव्यग्रन्थः वर्तते। अनन्तरं पंचतंत्रस्य विषयवस्तुविषयेपि अस्माभिः ज्ञातं, तत्र काः कथाः सन्ति, कस्मिन् कस्मिन् विषये सन्ति इति अतीव संक्षेपेण अस्माभिः तदानीं ज्ञातमासीत्। तदनन्तरम् अस्माकं यः पाठ्यग्रन्थः वर्तते हितोपदेशः, तस्यापि परिचयः अस्माभिः प्राप्तः। तत्र मित्रलाभे याः कथाः सन्ति, काककच्छपमृगादीनां कथाः, तस्याः कथायाः विषयेपि अस्माभिः ज्ञातम्। अनन्तरं वृद्धव्याघ्रपथिकयोः कथाविषयेपि अतीव संक्षिप्ता चर्चा तत्र अस्माभिः कृता आसीत्। तदनन्तरं मृगकाकादीनां कथाविषये, गृध्रमार्जारयोः कथाविषये, मूषकपरिव्राजकयोः कथाविषये, वृद्धवणिजः कथाविषये, अथ च आखेटकसूकरादीनां कथाविषये, लावण्यवत्याः कथाविषये, सृगालहस्तिनोः कथाविषये अस्माभिः किञ्चित् ज्ञातमासीत्। मया उक्तमासीत् यत् एताः कथाः यद्यपि पृथक् पृथक् रूपेण अत्र दीयन्ते, तथापि एतासां कथानां पार्थक्येन अस्तित्वं नास्ति। एताः कथाः परस्परम् अनुस्यूताः सन्ति। इदानीं यः भवता अस्मिन् व्याख्याने भवतः यः पठनीयः विषयः वर्तते, तत्र वस्तुतः मित्रलाभस्य यः प्रस्तावः अस्ति, ग्रन्थकारः कथं मित्रलाभे कथानां प्रस्तावं कृतवान्, अथ च तदनन्तरं प्रथमकथा या वर्तते तद्विषयेपि चर्चां वयम् अत्र करिष्यामः। मित्रलाभस्य यत् कथामुखं वर्तते तदेवं वर्तते यत् पाटलिपुत्रनगरे प्राचीनकाले कश्चन सुदर्शननामा राजा आसीत्। सः राजा अतीव विद्वान् आसीत्। एकवारं कुत्रचित् गच्छन् सः केनापि पठ्यमानं श्लोकद्वयं श्रुतवान्। तत्र श्लोकः, प्रथमः श्लोकः एवमस्ति: अनेक संशयोच्छेदी परोक्षार्थस्य दर्शकं सर्वस्य लोचनं शास्त्रं यस्य नास्त्यन्ध एव सः। अर्थात अत्र शास्त्रस्य महत्त्वं प्रतिपादितं वर्तते। शास्त्रं कीदृशं भवति? अनेक संशयोच्छेदी भवति। अनेके ये संशयाः अस्माकं जीवने आयान्ति, तेषाम् उच्छेदं शास्त्रं करोति। पुनः परोक्षार्थस्य दर्शकं भवति शास्त्रम्। परोक्षार्थः अर्थात भविष्यदादयः ये परोक्षार्थाः भवन्ति, तेषामपि दर्शकं भवति। तान् अस्माकं सम्मुखे समुपस्थापयति। किमुपस्थापयति? शास्त्रमुपस्थापयति। अथ च सर्वस्य लोचनं भवति शास्त्रम्। अतः येन शास्त्रं नाधीतं, यस्य सविधे शास्त्रं नास्ति, सः अंध एव वर्तते। तस्य संज्ञा अंधसंज्ञा वर्तते। सः किमपि द्रष्टुं न शक्नोति। नेत्राभ्यां विहीनः एव वर्तते। तृतीयं नेत्रं शास्त्रम् अस्माकं संप्रदाये कथितं वर्तते। अतः अत्र कविः शास्त्राणां महत्त्वं प्रतिपादितवान् अस्ति। पुनः सः वदति, द्वितीयः श्लोकः कीदृशः वर्तते: यौवनं धनसम्पत्तिः प्रभुत्वमविवेकिता एकैकमप्यनर्थाय किमु यत्र चतुष्टयम्। यौवनं यद्वर्तते, युवावस्था, धनसम्पत्तिः अर्थात धनादिकं यद्वर्तते, पुनः प्रभुत्वं, स्वामित्वं, कुत्रचित् अस्माभिः अधिकारः यः लभ्यते, और अविवेकिता अर्थात विवेकशून्यता इति एतत् चतुष्टयं यदस्ति, तेषु एकैकमपि अनर्थकरं भवति। अर्थात
एकाकी यौवनमेव अनर्थाय भवति, एकाकिनी धनसम्पत्तिः एव अनर्थाय भवति, एकाकी प्रभुत्वमेव अनर्थाय भवति, एकाकिनी अविवेकिता एव अनर्थाय भवति। यदि नाम कुत्रचित् एतेषां चतुर्णामपि एकत्र समवायः अस्ति तर्हि किं वक्तुं शक्यते, अर्थात् समवायस्तु अवश्यमेव विनाशं कर्तुं शक्नोति। एतत् श्लोकद्वयं सः राजा श्रुतवान्। तत्श्रवणानन्तरं राजा किं चिन्तितवान् यत् तस्य ये पुत्राः सन्ति ते पुत्राः वस्तुतः अनधीतशास्त्राः सन्ति, तैः शास्त्रं कदापि नाधीतं वर्तते। अतः राजा चिन्तितः अभवत्, तस्य मनसि महती चिन्ता जाता, मम पुत्राणां जीवने किं भविष्यति। सः स्वपुत्राणां शिक्षार्थं यदा चिन्तितः अभवत् तदा स्वीयां पण्डितसभाम् आहूतवान्। तत्र सर्वेपि पण्डिताः आगताः, पंडिताः तत्र राजसभायाम् उपविष्टाः आसन्। अतः राजा तान् पण्डितान् दृष्ट्वा उद्घोषणां कृतवान्, यः अस्ति कश्चित् एवं भूतो विद्वान् यः मम पुत्राणाम् अनधिगतशास्त्राणां नीतिशास्त्रोपदेशेन पुनर्जन्म कारयितुं समर्थः। सः पृष्टवान् पण्डितान् यत् मम ये पुत्राः सन्ति ते कीदृशाः सन्ति, अनधिगतशास्त्राः सन्ति, न अधिगतं शास्त्रं यैः ते तादृशाः मम पुत्राः सन्ति। अतः तेषां कृते नीतिशास्त्राणाम् उपदेशः दातुं कः समर्थः अस्ति। ते नीतिशास्त्रम् अधीत्य पुनः तेषां जन्म भविष्यति। अस्माकं भारतीयसंस्कृतौ विद्यायाः अध्ययनानन्तरं पुनः जन्म भवति मानवस्य। उपनयनसंस्कारः अस्माकम् एतदर्थमेव कल्पितः वर्तते। तो तदर्थं सः वदति पुनर्जन्म कारयितुं समर्थः अस्ति कश्चन। पंडितानां मनसि क्षणं यावत् पंडिताः सर्वे स्तब्धाः आसन्। तेषु कोऽपि किमपि वक्तुं समर्थः नाभवत्। किन्तु एतत् श्रुत्वा विष्णुशर्मा नाम कश्चन पंडितः, यह पंडितः कीदृशः आसीत्, सकल नीतिशास्त्र तत्त्वज्ञः आसीत्। सर्वेषु नीतिशास्त्रेषु तस्य महती गतिः आसीत्। सः नीतिशास्त्रस्य तत्त्वं जानाति स्म। अतः सः पंडितः सभायाम् उत्थाय उक्तवान्, श्रीमन्तः, अहं भवतां पुत्राणाम् अध्यापनं करिष्यामि, तेषां कृते नीतिशिक्षाम् अहं दास्यामि, मम कृते आज्ञा प्रदेया इति एवं यदा विष्णुशर्मा प्रोवाच तदानीं राजा राजपुत्रान् तस्य सविधे प्रेषितवान्। अनन्तरं किमभवत्, विष्णुशर्मा राजपुत्रान् उक्तवान्, हे राजपुत्राः, काव्यशास्त्रविनोदेन कालो गच्छति धीमतां, व्यसनेन च मूर्खाणां निद्रया कलहेन वा। सः उक्तवान्, ये धीमन्तः ये भवन्ति, धीमन्तः अर्थात् बुद्धिमन्तः भवन्ति, विद्वांसः भवन्ति, तेषां कालः कथं गच्छति, काव्यशास्त्र विनोदेन गच्छति। काव्यस्य विनोदे अथवा शास्त्रस्य विनोदे ते स्वीयं कालं यापयन्ति। परस्परं काव्यशास्त्राणां चर्चां कुर्वन्तः ते स्वीयं कालं यापयन्ति। किन्तु ये मूर्खाः भवन्ति ते किं कुर्वन्ति, यत् व्यसनं कुर्वन्ति अथवा कलहं कुर्वन्ति अथवा निद्रया कालं क्षपयन्ति। तेषाम् इतः अन्यत् किमपि कार्यं न भवति। अतः अहं किं करोमि, भवन्तः मम सविधे शिक्षार्थं समागताः सन्ति, भवतां पिता मम सविधे भवतः अध्यापनार्थं प्रेषितवान् अस्ति, किन्तु अहं किं करिष्यामि, भवतां मनोविनोदाय काककूर्मादीनां विचित्रां कथयिष्यामि। अहं मनोविनोदाय भवतां काककूर्मादीनां विचित्रां कथां कथयिष्यामि। यतोहि किमस्ति, कथामाध्यमेन शिक्षायाः यत् महत्त्वमस्ति तस्य वस्तुतः प्रभावः अधिकं भवति। कथामाध्यमेन शिक्षायाः शिक्षितविषयाणां प्रभावः आधिक्येन भवति। अतः सः विष्णुशर्मा आदौ काककूर्मादीनां विचित्रां कथां कथयितुं प्रारब्धवान्। राजपुत्रैः किमुक्तम्, आर्य कथ्यतां। तदानीं विष्णुशर्मा अवदत्, असाधना वित्तहीना बुद्धिमन्तः सुहृत्तमाः साधयन्त्यासु कार्याणि काककूर्म मृगाखुवत्। सः वदति कि ये असाधनाः भवन्ति, साधनरहिताः भवन्ति, वित्तहीनाः भवन्ति, धनरहिताः भवन्ति,
किंतु बुद्धिमन्तः सुहृत्तमाः भवन्तु मित्रवर्याः भवन्ति ते स्वीयं कार्याणि आशु कथं स्वीयानि कार्याणि आशु कथं साधयन्ति यथा काकः कूर्मः मृगः मूषकः यथा एते सर्वे परस्परं मिलित्वा एते परस्परं किमासन् बुद्धिमन्तः सुहृत्तमाः सन् मिलित्वा स्वीयं कार्यं साधितवन्तः तद्वत् असाधनाः अपि वित्तहीनाः अपि स्वीयं कार्यं साधयितुं शक्नुवन्ति। पुनः राजपुत्राः पृष्टवन्तः कथमेतत् अर्थात् एतत् कथं भवितुमर्हति यः साधनहीनः अस्ति यः वित्तहीनः अस्ति ते कथं स्वीयं कार्यं साधयितुं शक्नुवन्ति। अनन्तरं कौतूहलोत्पादनपुरस्सरं विष्णुशर्मा कथां श्रावयितुम् आरब्धवान्। सः उक्तवान् गोदावरी नदी तीरे विशालः शाल्मली तरुः वर्तते। कथायां यद् भवति तत्सर्वं वर्तमानकाले एव भवति। पूर्वम् आसीत् इति प्रायशः कथाकाराः न वदन्ति। तो काचित् गोदावरी नदी अस्ति तत्र विशालः शाल्मली तरुः वर्तते। तत्र शाल्मली तरौ किं भवति नानादिग्देशादागत्य पक्षिणः निवसन्ति। पक्षिशब्देन नाना जातीयानां पक्षिणां निवासस्थली आसीत् सः शाल्मली वृक्षः इति ज्ञायते। तो तत्र नानादिग्देशादागत्य पक्षिणः निवसन्ति। एकदा प्रातःकाले किम् अभवत् लघुपतनकनामा यः वायसः आसीत् सः तत्र भ्रमन्तं पाशहस्तं व्याधं दृष्टवान्। तदानीं प्रातःकाले सः यदा उत्थितः शयनात् तदानीं काकः किं दृष्टवान् यद् एकः व्याधः लुब्धकः अत्र भ्रमति तस्य हस्ते पाशः वर्तते। सः तं दृष्ट्वा अचिन्तयत् किमर्थम् अयं भ्रमति। एवं विचार्य अयं व्याधः किमर्थम् अत्र आगतः पक्षिणाम् अस्माकं निवासे अयं व्याधः किमर्थं प्राप्तः इति तस्य चिन्ता जाता। अतः एवं विचार्य सः तस्य अनुसरणम् आरब्धवान्। तस्य पृष्ठतः सः अनुगमनं कृतवान् काकः व्याधस्य। तदनन्तरं काकः किं पश्यति यत् सः व्याधः तण्डुलकणान् भूमौ विकीर्य जालं विस्तारयन् अस्ति। सः स्वहस्ते यत् पाशं गृहीतवान् आसीत् यं पाशं गृहीत्वा सः आगतः आसीत् तो सः किं कृतवान् आदौ तण्डुलकणान् तत्र विकीर्य अनन्तरं जालमपि तत्र प्रसारितवान्। पुनः किम् आत्मानं किं कृतवान् तत्रैव प्रच्छन्नो भूत्वा सः स्थितः। सः व्याधः तत्रैव कस्मिन्नपि वृक्षस्य सविधे अथवा इतस्ततः कुत्रचित् प्रच्छन्नः अर्थात् निलीयमानः आत्मानं गोपयित्वा तत्रैव स्थितः अभवत्। एतदनन्तरं किम् अभवत् अस्मिन्नेव काले तत्र चित्रग्रीव नाम कश्चन कपोतराजः सपरिवारः तत्र आगतः। सर्वान् कपोतान् यदा चित्रग्रीव नाम कपोतराजः आगच्छति स्म तदानीं तस्य ये परिवार सदस्याः आसन् अन्ये कपोताः आसन् ते किं कृतवन्तः ते तण्डुलकणान् दृष्टवन्तः। तण्डुलकणान् दृष्ट्वा तेषां मनसि लोभः समागतः। अतः कणलुब्धाः ते किम् अत्रैव वयं गत्वा अन्नकणान् खादामः इति तेषां मनसि आगतम्। अतः ते यदा कर्णलुब्धमानसाः दृष्टाः चित्रग्रीवेण तदा चित्रग्रीवः तान् बोधयन् अवदत् अत्र निर्जने वने तण्डुलकणानां सम्भवः कथं भवितुमर्हति। वस्तुतः अत्र कोऽपि जनः नास्ति महदरण्यम् एतद्वर्तते अत्र तण्डुलकणानां सम्भवः कथमपि भवितुं नार्हति। वस्तुतः यदि अत्र तण्डुलकणाः दृश्यन्ते तर्हि अवश्यमेव अस्माकं कृते एतत् कष्टकरं भवितुमर्हति कल्याणप्रदं न भवितुमर्हति। अतः एवं तत्र वस्तुतः गत्वा तण्डुलकणाः अस्माभिः न भोक्तव्याः। किन्तु ते ये तस्य परिवार सदस्याः आसन् अन्ये कपोताः ते चित्रग्रीवस्य वचनेन सन्तुष्टाः न आसन्। अतएव किमभवत् ते बलात् तत्र यदा गन्तुं प्रयतितवन्तः तदा चित्रग्रीवः उक्तवान् यत् तण्डुलकणलोभेन अस्माभिः अपि तथा भवितव्यं। यथा
कंकणस्य लोभेन कश्चन पथिकः व्याघ्रेण मारितः आसीत्। सा एकं पद्यं तत्र अवदत्। कंकणस्य तु लोभेन मग्नः पंके मृदुस्तरे वृद्धव्याघ्रेण संप्राप्तः पथिकः संमृतो यथा। कंकणस्य लोभेन मृदुस्तरे पंके मग्नः यः पथिकः सः व्याघ्रेण वृद्धव्याघ्रेण संप्रातः यथा संमृतः तद्वत् अस्माकमपि दशा भविष्यति। अनन्तरं किं जातं यत् चित्रग्रीवः पुनः स्वीयं कथां कथितुम् आरब्धवान् यत् कश्चन वृद्धव्याघ्रः आसीत्। सः तडागस्य तटे स्नातः कुशहस्तः उपविष्टः आसीत्। वृद्धत्वात् तस्य गतिः तत्र आखेटाकरणे न भवति स्म। अतः स्नानादिकं कृत्वा सः कुशहस्तः दानं दातुं तत्रैव तडागस्य तटे उपविष्टः आसीत्। सः पथिकान् वदति। यः कोऽपि पथिकः तेन मार्गेण गच्छति तान् पथिकान् सः वदति, भो भो पान्थाः इदं सुवर्णकङ्कणं गृह्यताम्। अन्ये ये चतुराः पथिकाः सन् ते तु तस्य वचने अवधानं न यच्छन्ति स्म, किन्तु कश्चन एकः अतीव लोभी पथिकः तेन मार्गेण गच्छन् आसीत्। तस्य सिंहस्य व्याघ्रस्य वचनं श्रुत्वा सः पुनः लुब्धो जातः। तस्य मनसि एवं भावः आगतः यत् अयं कङ्कणं दातुं शक्नोति, तेन मम कल्याणं भवितुमर्हति। तथापि सः पथिकः पृष्टवान्, कुत्र ते कङ्कणं? ते कङ्कणं कुत्र वर्तते? व्याघ्रः हस्तं प्रसार्य तत् कङ्कणं दर्शितवान् यत् मम मुष्टौ एतत् कङ्कणं वर्तते, इदं वर्तते। अहं तु हस्ते गृहीत्वा एव दानं दातुम् अत्र उद्यतोऽस्मि, अतः एतदागत्य स्वीकरोतु। पुनः पान्तः अपृच्छत्, भवान् हिंसात्मकः प्राणी वर्तते, अतः भवान् मां तत्र प्राप्य खादितुं शक्नोति, अतः किमर्थं भवतः सविधे अहम् आगच्छामि इति मम तु भवति विश्वासः नास्ति। भवान् व्याघ्रः अस्ति, वृद्धः अस्ति अथवा युवा, सा भिन्ना कथा, किन्तु भवान् व्याघ्रः अस्ति, अतः भवति मम विश्वासः न उत्पद्यते। तदानीं व्याघ्रः अवदत्, पान्थ प्रागेव यौवनदशायाम् अहम् अतीव दुर्वृत्तः आसम्। वस्तुतः यदा मम यौवनदशा आसीत् तदा अहम् अतीव दुर्वृत्तः आसम्, किन्तु मम दुर्वृत्ततां दृष्ट्वा कश्चन धार्मिकः यः पण्डितः आसीत् सः माम् उपदिष्टवान् यत् भवता एवं न करणीयम्, अतः अहं किम् इदानीं करोमि, सम्प्रति दानधर्मादिकं वार्धक्ये चरन् अस्मि। मम दानधर्मादि क्रिया इदानीं प्रचलति, अतः सम्प्रति अहं स्नानशीलः अस्मि, दाता अस्मि, वृद्धः अस्मि, अपि च गलितनखदन्तः अस्मि। आखेटं तु केनचित् नखैः अथवा दन्तैः भवति, तो मम न तु नखाः सन्ति न दन्ताः सन्ति, अत एव मयि त्वया विश्वासः करणीयः। अहं कथञ्चिदपि भवता सह अविश्वासं न करिष्यामि, न वा इदानीं मम सा प्रवृत्तिः वर्तते। अहं तु इदानीं केवलं दानदाता अस्मि, धर्मादिकार्यं करोमि, अत एव भवतः आह्वानं करोमि, आगच्छ सुवर्णकङ्कणं गृह्णातु। पुनः सः व्याघ्रः पथिकम् उक्तवान् यत् भवान् सरसि स्नात्वा अस्मिन् तडागे स्नात्वा इदं सुवर्णकङ्कणं गृहाण। ततो कथञ्चित् तदनन्तरं कथञ्चित् पथिकस्य मनसि विश्वासः जातः। सः तत् किं लोभात्, यदा कङ्कणलोभात् यदा सरः स्नातुं प्रविष्टः तदानीं सरसि वस्तुतः जलस्य अधोभागे महत् पङ्कः आसीत्, अत एव तस्मिन् पङ्के सः निमग्नः जातः। यदा निमग्नः जातः तदा पलायितुमक्षमः, यदा पलायितुमक्षपः तदा तं पङ्के पतितं दृष्ट्वा व्याघ्रः अवदत्। व्याघ्रः किम् अवदत् यत् महापङ्के पतितोऽसि भवान्, अतस्त्वाम् अहम् उत्थापयामि इत्युक्त्वा, यतो हि सः वृद्धः आसीत् व्याघ्रः, साक्षात् आक्रमणं कर्तुं न शक्नोति स्म, अत एव सः किं कृतवान्, सः अतीव दैन्यभावेन
अवदत् यद् भवान् महापङ्के पतितोऽसि अतः अहं तव उत्थापनार्थम् आगच्छामि। एवं शनैः शनैः तस्य सविधे गत्वा किं कृतवान्, व्याघ्रः तं पथिकं धृतवान्। तेन व्याघ्रेण गृहीतः सः पान्थः तदानीम् अचिन्तयत्, नदीनां शस्त्रपाणीनां नखिनां शृङ्गिणां तथा विश्वासो नैव कर्तव्यः स्त्रीषु राजकुलेषु च। सः एवं विचारितवान् यत् नद्यः याः सन्ति तासु शस्त्रपाणयः ये सन्ति, अर्थात येषां हस्ते शस्त्रं वर्तते, नखिनाम् अर्थात नखवन्तः ये प्राणिनः भवन्ति यथा सिंहाः अन्ये च तत् शुनकाः, शृङ्गिणः येषां शृङ्गः भवति, तेषु कदापि विश्वासः न कर्तव्यः, ते कदापि अस्माकं हानिं कर्तुं शक्नुवन्ति इति चिन्तयन्नेव असौ यः पथिकः आसीत् सः व्याघ्रेण व्यापादितः अर्थात मारितः। अयं व्याघ्रः अतीव बुभुक्षितः आसीत्, अतः भोजनरूपेण तं पथिकं स्वीकृतवान्। अतः सर्वथा अविचारितं कर्म न कर्तव्यम् इति चित्रग्रीवः कपोतान् उपदिष्टवान्। किन्तु एतद्वचनं श्रुत्वा कश्चित् कपोतः सदर्पं साहंकारम् आह उक्तवान्, आह किमेवम् उच्यते। सः विरोधं कृतवान् चित्रग्रीवस्य वचनानाम्। अस्याः कथायाः माध्यमेन चित्रग्रीवः यद् वक्तुम् इच्छति स्म तस्य आह किमेवम् उच्यते इत्युक्त्वा अन्यः विरोधं कृतवान्। तदानीं सः किं वदति विरोधी, वृद्धस्य वचनं ग्राह्यम् आपत्कालेषुपस्थिते सर्वत्रैवं विचारे च भोजनेऽपि प्रवर्तनम्। सः वदति कि वृद्धस्य वचनं यद् भवति तो वृद्धस्य वचनं केवलम् आपत्काले स्वीकरणीयं, वस्तुतः सर्वत्र वृद्धानां वचनं न स्वीकरणीयम्, अन्यथा तु भोजनमपि कर्तुं न शक्यते यदि वृद्धानां वचनं स्वीक्रियते इति कृत्वा कश्चन कपोतः एतदुक्त्वा तस्य चित्रग्रीवस्य यः प्रस्तावः आसीत् यत् तत्र अस्माभिः गत्वा कणादिकं न भोक्तव्यं तस्य विरोधं कृतवान्। तदनन्तरं किमभवत्, तण्डुलकणलोभेन नभोमण्डलात् अवतीर्य सर्वे कपोताः तत्र उपविष्टाः। तत्र किम् अभवत्, यद्यपि चित्रग्रीवः यद्वदति स्म तदेव सम्यक् आसीत्, किन्तु कश्चन विरोधी तत्र यदा विरोधं कृतवान् तदा सर्वे ये कपोताः आसन् ते आकाशमण्डलात् पृथिव्याम् आगताः, तत्र कर्णलोभात् तत्रैव उपविष्टाः। तदर्थं विष्णुनारायणपण्डितः वदति, सुमहान्त्यपि शास्त्राणि धारयन्तो बहुश्रुताः छेत्तारः संशयानाञ्च विनश्यन्ते लोभमोहिताः। अर्थात ये शास्त्राणि धारयन्तः सन्ति, सम्यक्तया शास्त्रस्य अध्ययनं कृतवन्तः सन्ति, अथ च बहुश्रुताः सन्ति, अन्येषां संशयानां छेत्तारः सन्ति, तेपि लोभमोहिताः क्लिश्यन्ते। लोभेन यदि ते लुब्धाः भवन्ति तर्हि तेषामपि क्लेशाः भवन्ति। अतः एतत् पद्यम् अतीव समीचीनमस्ति। अतः पुनः पठामि, सुमहान्त्यपि शास्त्राणि धारयन्तो बहुश्रुताः छेत्तारः संशयानाञ्च क्लिश्यन्ते लोभमोहिताः। एतदस्माकं जीवनस्य कृते अतीव उपयोगी वर्तते। अनन्तरं ते सर्वे जालनिबद्धाः जाताः, ये कपोताः आसन् आकाशात् अवतीर्य तत्र उपविष्टाः कणलोभात्, तेन व्याधेन तत्र जालमपि विस्तीर्णमासीत्, अत एव ते जालनिबद्धाः जाताः। ततो यस्य वचनात् तत्र अवलम्बिताः तं सर्वे तिरस्कुर्वन्ति स्म। तो चित्रग्रीवस्य यः विरोधं कृतवान् आसीत्, अथ च यः उक्तवान् आसीत् यदेवं वस्तुतः सर्वत्र अस्माभिः शङ्का न करणीया इति उक्तवान् आसीत्, जाले पतिताः सर्वे तस्य तिरस्कारं कर्तुम् आरब्धवन्तः। तदानीं तस्य तिरस्कारं श्रुत्वा चित्रग्रीवः उवाच, वस्तुतः अयम् अस्य दोषः नास्ति, अहं वदामि स्म, अयं विरोधं कृतवान्, वयं सर्वे पुनः अत्र आगत्य जाले पतिताः, अयम् अत्र अस्यैव दोषः अस्ति इति न।
कथम आपदाम आपतंतीनाम हितोप्यायाति हेतुताम मातृजंघा ही वत्सस्य स्तंभो भवति बंधने इति सः उक्तवान्। तदनन्तरं चित्रग्रीवः उक्तवान् यद् विपत्काले विस्मय एव कापुरुषलक्षणं। वस्तुतः इदानीं यदासीत् तत्तु जातमेव। इदानीम् अस्माभिः कुत्रापि किमपि कर्तुं न शक्यते। अस्य निन्दनं यदि क्रियते, अस्य तिरस्कारः यदि क्रियते, तेन तु अस्माकं कल्याणं भवितुं नार्हति। अतः अस्माभिः किं करणीयं? वस्तुतः विस्मयः न करणीयः। विपत्तिकाले यः कापुरुषः भवति स एव विस्मयं करोति। अतः अस्माभिः किं करणीयं? धैर्यम् अवलम्ब्य प्रतीकारः चिन्तनीयः। कथम् इदानीं विपत्तितः अस्माकं मुक्तिः भवितुमर्हति, कथम् अस्माकं सर्वेषां प्राणानां रक्षणं भवितुमर्हति इति अस्माभिः विचारणीयं। सः एकं वाक्यम्, एकं पद्यम् अतीव महत्वपूर्णम् उपस्थापयति। विपतिधैर्यमथाभ्युदये क्षमा सदसि वाक्पटुता युधि विक्रमः यशसि चाभिरुचिर्व्यसनं श्रुतौ प्रकृतिसिद्धमिदं हि महात्मनाम्। अर्थात अस्माभिः किं करणीयं? विपदि अर्थात विपत्तौ धैर्यम् अवलम्बनीयं। यदा विपत्तिः आयाति तदा धैर्येण कार्यं करणीयं। तेन तदानीम् अस्माभिः अतीव चिन्तितेन न भाव्यम्। अस्माभिः चिन्ता न करणीया। यदा अभ्युदयः लभ्यते तदानीम् अस्माकं क्षमायाः आधिक्यं भवेत्। क्षमा सदसि वाक्पटुता, अस्माकं सदसि वाक्पटुता भवेत्। युधि अर्थात युद्धस्थले विक्रमः पराक्रमः भवेत्। और अस्माकम् अभिरुचिः कुत्र भवेत्? यशसि भवेत्। अथ च व्यसनं कुत्र भवेत्? श्रुतौ भवेत्। श्रुतिवचने वेदादि वचनेषु भवेत्। एतत् महात्मनां प्रकृतिसिद्धं भवति। ये महात्मानः भवन्ति ते एवं कुर्वन्ति, विपत्तौ धैर्यं धारयन्ति। अतः वयम् अस्माभिः महाजनो येन गतः स पन्थाः इति न्यायेन विपतिधैर्यम् इति उक्तिः आश्रयणीया। धैर्येण अस्माकं रक्षणस्य उपायः विचारणीयः। तर्हि इदानीम् अस्माभिः किं करणीयं? सर्वैः एकचित्तीभूय जालम् आदाय उड्डीयताम् इति विचिन्त्य पक्षिणः सर्वे जालम् आदाय उत्पतिताः। अनन्तरं सव्याधः सुदूरात् जालाः ततस्तेषु चक्षुः विषयातिक्रान्तेषु पक्षिषु च व्याधः निवृत्तः। यदा सर्वे पक्षिणः ततः उत्पतिताः, व्याधः किञ्चित् कालं यावत् पश्यति स्म तान्, किन्तु तदनन्तरं किम् अभवत्? तदनन्तरं ते पक्षिणः तस्य चक्षुर्भ्याम् अतिक्रान्ताः जाताः। अतः व्याधः ततः निवृत्तो अभवत्। तदनन्तरं लुब्धकम् अर्थात् तं व्याधं निवृत्तं दृष्ट्वा कपोताः ऊचुः किमिदानीं कर्तुमुचितं? इदानीम् अस्माभिः किं करणीयं? यत् हि पादेषु तु अस्माकं जालमस्ति। तदा चित्रग्रीवः उवाच माता मित्रं पिता चेति स्वभावात् त्रितयं हितं कार्यकारणतश्चान्ये भवन्ति हितबुद्धयः। स वदति माता अस्माकं या माता भवति, अस्माकं या मित्रं भवति, पिता भवति, एते त्रयोपि स्वभावात् अस्माकं हितचिन्तकाः भवन्ति। तत्र निस्वार्थं ते अस्माकं हितं चिन्तयन्ति। अतः हिरण्यकस्य सविधे गतवन्तः। हिरण्यकश्च किं कृतवान्? ससम्भ्रमं बहिः निस्सृत्य पृष्टवान् यत् अहम् अतीव पुण्यवान् अस्मि, अतीव भाग्यशाली अस्मि, यत् मम प्रिय सुहृत् मम मित्रं यद्वर्तते चित्रग्रीवः, सः चित्रग्रीवः अत्र समागतोऽस्ति। अतः तान् पाशबद्धान् दृष्ट्वा सविस्मयः भूत्वा सः क्षणं स्थित्वा पृष्टवान् मित्रचित्रग्रीव एतत् किमस्ति? चित्रग्रीवः अवदत् सखे अस्माकं प्राक्तनजन्मकर्मणः एतत् फलमस्ति। एतत् श्रुत्वा हिरण्यकः चित्रग्रीवस्य बन्धनं छेत्तुं सत्वरम् उपस्थितः अभवत्।
तदनन्तरं केवलं चित्रग्रीवस्य बन्धनं छेत्तुं सः उपस्थितः अभवत्। तदानीं चित्रग्रीवः उवाच, मित्र मा एवम् अस्मदाश्रितानां येषां तावत् सर्वेषां पाशान् छिन्धि तदा मम पाशं पश्चात् छेत्स्यति। हिरण्यकः अपि आह अहम् अल्पशक्तिः दन्ताः च मे कोमलाः तदेतेषां पाशान् छेत्तुं कथं समर्थः। तद्यावन्तः दन्ताः न त्रुट्यन्ति तावत् तव पाशं छिनद्मि। तदनन्तरम् एतेषामपि बन्धनं यावत् शक्यं छेत्स्यामि। तदनन्तरं चित्रग्रीवः उक्तवान्, अस्तु एवं, तथापि यथाशक्ति एतेषां बन्धनं खण्डय। हिरण्येन उक्तम्, आत्मपरित्यागेन यत् आश्रितानां परिरक्षणं तन्न नीतिविदां सम्मतम्। चित्रग्रीवः तदानीम् उक्तवान्, सखे नीतिः तावत् ईदृशी एव, किन्तु अस्मदाश्रितानां दुःखं सोढुं सर्वथा अहम् असमर्थोऽस्मि। अतः अहम् आदौ एतेषां बन्धनात् मोचनम् इच्छामि। तदनन्तरम् अतीव प्रसन्नमनाः प्रहृष्टमनाः पुलकितः सन् हिरण्यकः किं कृतवान्, तेषां समेषां बन्धनात् मुक्तिं कृतवान्। सः हिरण्यकः सर्वेषां बन्धनं कर्तयित्वा सर्वान् सादरं सम्पूज्य पुनः उक्तवान् यत् सखे चित्रग्रीव सर्वथा अत्र जालबन्धविधौ दोषम् आशंक्य आत्मनि अवज्ञा न कर्तव्या। सः वदति, हे चित्रग्रीव, वस्तुतः एतत् जातमस्ति, किन्तु भवद्भिः आत्मनः कल्याणम् अत्र न चिन्तनीयं। किमर्थं न चिन्तनीयं? शशिदिवाकरयोर्ग्रहपीडनं गजभुजङ्गमयोरपि बन्धनं मतिमतां च विलोक्य दरिद्रतां विधिरहो बलवानिति मे मतिः। सः वदति चित्रग्रीवः जीवनस्य शिक्षां ददाति यत् शशिदिवाकरयोः ग्रहपीडनं, शशिः चन्द्रः, दिवाकरः सूर्यः, तयोः अपि ग्रहपीडनं भवति, राहुः तौ अपि ग्रसति। एवमेव गजः कीदृशः, कियान् विशालः भवति, भुजङ्गमः सर्पः कियान् विषधरः भवति, तथापि तयोः बन्धनं भवत्येव। अथ च मतिमन्तः ये भवन्ति, विद्वांसः ये भवन्ति, तेषामपि दरिद्रता विलोक्यते एव संसारे। अतः विधि बलवान् अस्ति, वस्तुतः संसारे अन्यः कोऽपि न बलवान् अस्ति। अतः न केनापि न कस्यचिदपि कथनेन भवतः बन्धनम् अभवत्, अपितु विधेः प्राबल्यात् भवतः बन्धनम् अभवत् इति कृत्वा भवद्भिः कदापि तत्र दोषस्य आशंका न करणीया इति। एवं प्रबोध्य चित्रग्रीवः तेषाम् आतिथ्यं कृत्वा आलिङ्ग्य च पुनः किं कृतवान्, यथेष्टदेशान् तान् प्रेषितवान्। एषा आसीत् अत्र प्रतिपादिता या कथा। भवद्भिः हितोपदेशस्य मित्रलाभे कथं मनोहारी कथानां सन्निवेशः अस्ति इति भवद्भिः ज्ञातुं शक्यते। वस्तुतः तत्र अन्याः अपि कथाः सन्ति, यथा अस्माभिः पूर्वं निर्दिष्टमस्ति, तथापि अत्र समयाभावात् अस्माभिः सर्वासां कथानां व्याख्यानं कर्तुं न शक्यते। तत्सर्वं भवद्भिः वस्तुतः ग्रन्थे पठनीयम्। अत्र यथा मध्ये मध्ये मया नैकानि सुभाषितानि प्रस्तुतानि, अत्र तादृशानि नैकानि सुभाषितानि अत्र विद्यन्ते। यानि सुभाषितानि सभायां श्रावयितुं योग्यानि सन्ति, अस्माकं जीवने प्रभावम् उत्पादयितुं समर्थाः सन्ति। अथ च यत्र कुत्रापि वार्तालापे अस्माभिः तेषां सुभाषितानाम् उपस्थापनं कर्तुं शक्यते। अत एव अहम् आगामिनि पाठे भवतां कृते केषाञ्चित् सुभाषितानां व्याख्यानं करिष्यामि। कथास्तु भवद्भिः स्वयमेव तत्र ग्रन्थे पठनीयाः। केवलं निदर्शनार्थम् इयम् एका कथा मया अत्र प्रस्तुता चर्चिता। अतः एव भवतां शुभं कामयमानः अहं पुनः पुनः धन्यवादान् वितरन् विरमामि। धन्यवादाः।